समुद्रस्य गृहाय मे ऋतुकालोद्भव पुष्पान् समर्पयामि ओम सत्योर्भवेद्ये नानामन्त्रे सुसंयुता आश्रय सर्वदेवानां निरतं मम अशोकशमक्यमावः जीवनं जतिकार्ष साक्षात् स्थापितं प्रत्यक्षदेवं दर्शय ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्धा आचमनीयं समर्पयामि मंगलं विघ्नराजाय मंगलं सर्वपूर्वजः मंगलं गणनाथाय मंगलं हरसूनवे मंगलं विघ्नराजाय विघ्नहर्ते समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु गणपतिगौर्यै नमः वेदोक्तवर्णदिव्यमन्त्रपुष्पार्थे अक्षतानि समर्पयामि नमस्कारान् करोमि आरोहयामि गजानारोहयामि अश्वानारोहयामि मूषिकानारोहयामि समस्तराज्योपचार शक्तोपचार भक्तोपचार देवोपचार पूजने सर्वात्मका सर्वं श्री विघ्नकर्ता महागणाधिपति देवता प्रियन्ता अनयाचरित गणपति गौरी देवता प्रसादेन शिरसा गृह्णामि उत्तरोत्तराभिवृद्धिरस्तु महागणपति देवता बृहस्पति प्रसोदा सारामञ्चन्द्वगुम् असः फलधान्यकल्पोक्त सकल प्राप्ति निवेदयान्तु पुष्पं परिकल्पयामि वायुस्तत्वात्मनि धूपं परिकल्पयामि तेजस्तत्वात्मनि दीपं परिकल्पयामि अमृततत्वात्मनि अमृतपहारनैवेद्यं परिकल्पयामि सर्वतत्वात्मनि ताम्बूलादि सर्वोपचार पूजार्थे आवाहयामि सुदर्शनमावाहयामि स्थापयामि पूजयामि नमस्कारान् करोमि तथा महाबलः तेन त्वां प्रतिबध्नामि रक्षयमाचलमाचल आचरणोनाभिवृद्धिकङ्कणं दृष्ट्यर्विनर्भक्तऋषभरक्षकङ्कणं करोणपमस्तमस्तमो ज्येष्ठराज ब्रह्मणस्पदानश्रवन्नोतिभिश्चेदसादनो महागणाधिपतिदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि ओम सुनीते पुनरस्मात् विरशपुरप्राणविहनो योगपश्येम सूर्यवच्चरन्दवनवदे ओम आपो इष्टाभ्यो भवाधारपूर्जे ददातनः योगशिवतमोऽर्थः देदेव मातरः भद्रञ्जमे महात्मे संविजमे ज्ञात्रञ्जमे शोचमे प्रशोचमे क्षीरञ्जमे रयञ्जमे मृतञ्जमे मृतञ्जमे क्षेत्रमे रामयञ्जमे देवानुच्चमे दीर्घायुमञ्जमे नामित्रञ्जमे भयञ्जमे आप्याय स्वसमेतुजे विश्वतस्व भविष्णीयः पादसुतङ्गते क्रमसिद्ध्योतिर्हृतेजोसे देवो वसुजात्मात्मचित्रेण पवित्रेण सूर्यस्य रश्मिभिः मधुवादामृतायते मधुक्षरन्ति सिन्धवः वीर्णः सन्तोषते अधयक्रमुदो दिवधर्मात्मकं नमस्ते दिव्याय नमने आयत्राय स्वहवीदुनाम्ने स्वादुर्वित्राय वरुणाय वायवे बृहस्पते नमस्ते गणपति यादात्मासु नित्योत्मे सत्यवच्मे भगवत्तारो श्रोतारो अवतारो अवानोचानमवशिष्ठो अवामे पूर्वमुच्चार्य वर्णादीं तदनन्तरं परतरः अर्थेन्दुलसितो वनस्वरो पूर्वरो समर्पयामि स्नानान्तरे शुद्ध आचमनीयं समर्पयामि पुष्पाणि प्रभ्यर्च द्वाराङ्गदादर्शामि पुष्टाङ्गेषणे केसरे धर्मभूतानां स्वामिभवभगे श्रीगन्धं ओम विनायकाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम गजाननाय नमः ओम द्वैमात्राय नमः ओम द्विमुखाय नमः ओम प्रमुखाय नमः ओम सुमुखाय नमः ओम महाकालाय नमः ओम महाबलाय नमः ओम हेरम्बाय नमः ओम लम्भजटालाय नमः ओम अस्वग्रीवाय नमः ओम महादर ओम प्रथमाय नमः ओम लग्नाय नमः ओम विघ्नकर्ते नमः ओम विघ्नहन्त्रे नमः ओम विश्वनेत्राय नमः ओम विराटाय नमः ओम मोदकप्रियाय नमः ओम कान्तिमते नमः ओम धृतिमते नमः ओम कामिने नमः ओम कमिन्द नमः ओम चिदमन्मदाय नमः ओम ऐश्वर्यकारणाय नमः ओम ध्यायसे नमः ओम यक्षकिन्नराय नमः ओम गङ्गदे नमः ओम भवगम्याय
अमेघनन्दाय नमः ओम विघ्नेश्वराय नमः ओम श्री गणपते नमः महागणपते नमः सिद्धि बुद्धि श्री नमः मध्य मध्य योगपानीयं समर्पयामि अमृताविधानसे उत्तरापोषणं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि ओम सर्वणानन्तरं ताम्बूलं निवेदयामि काण्डाकुलोहन्ते परे देवानो दूर्वे प्रथमसहस्रे सदेजः दक्षिणताम्बूलं समर्पयामि गणाधिपतिदेवताभ्यो नमः दिव्यनीराजनदीपं दर्शयामि नमस्कारान् करोमि नी कोरके जगमंता विचनुलेवैया मंगलहारति कनवैया नायका विनायका वेगमेरावैया नी कोरके जगमंता विचनुलेवैया मंगलहारति कनवैया नायका विनायका वेगमेरावैया तंतरु मुंदु कोचे वंदेनु लाभमु सकल चराचरमुలు సృష్టికర్తలందరూ నిన్ను ముందు కొలిచి వందేను లాభము ఏకనంత హేమనంత విగమిరవయ్యా ఏకనంత హేమనంత విగమిరవయ్యా మంగళహారతి గురవయ్యా నాయక వినాయక విగమిరవయ్యా నీ కొరకే జగమంతా విచనులేవయ్యా మంగళహారతి గురవయ్యా శివపార్వతి తనయుడవు జయగలవరు ఆశతో ఉన్న నీ భక్తుల పొగరవయ్యా ఆశతో ఉన్న నీ భక్తుల పొగరవయ్యా నాయక వినాయక జగమిరవయ్యా నీ కొరకే జగమంతా విచనులేవయ్యా మంగళహారతి గురవయ్యా జగమిరవయ్యా నీ కొరకే జగమంతా నాయక వినాయక జగమిరవయ్యా అనయా శ్రీ మహా మంగళ నిధాన దేవతర్యామి యేనాది సమస్త రాజ్యోపచార శక్త్యోపచామి విఘ్నకర్త మహాగణాధి దేవత ప్రియంతాం యజమాన మహాగణాధి దేవత పరిపూర్ణ అనుగ్రహ ప్రసాద సిద్ధిరస్తు తథాస్తు ఉత్తరోత్తరాభివృద్ధిరస్తు తథాస్తు మహాగణాధిపతి దేవత సంపూర్ణ అనుగ్రహ ప్రసాద సిద్ధిరస్వామి సమర్పయామి శ్రీదే ప్రణస్మాత్ విలక్షణ ప్రాణమేన సదాం సమర్పయామి పాదయోః పాద్యం సమర్పయామి हेरणाय रक्षजे अवश्यकतमोऽर्थः शरीरेव मातरः तस्मादङ्गमामवो यस्य क्षया निर्मता अनया श्रीस्कन्दायै नमः सर्वोपचारार्थिति स्नानं समर्पयामि करिष्यामः ओमाप्याय स्वसमेतुते विश्वदस्सोमवृष्णियो विष्णोरस्य वाजिनः ऋतुकालोद्भव पुष्पां समर्पयामि नमस्कारान् करोमि स्कन्दाय नमः तदादौ
अष्टोत्तर ओम पालनेत्रसुताये नमः ओम प्रभवे नमः ओम विकलाय नमः ओम प्रतिकाशोनवे नमः ओम शिखिवाहनाय नमः ओम त्रिषड्भुजाय नमः षट्नेत्राय नमः ओम शक्तिधराय नमः शिताशप्रबन्धनाय नमः ओम उन्मत्ताय नमः ओम सुरासेन्द्ररक्षकाय नमः ओम देवसनपदये नमः ओम प्राज्ञाय नमः ओम शिवस्वामिने नमः ओम गणस्वामिने नमः ओम सर्वस्वामिने नमः ओम सनातनाय नमः ओम अनन्तशक्तये नमः ओम अक्षोभ्याय नमः ओम पार्वतीप्रियनन्दनाय नमः ओम नमः ओम रुद्रमाय नमः ओम कमलासनसंस्तुताय नमः ओम एकवर्णाय नमः ओम त्रिवर्णाय नमः ओम चतुर्वर्णाय नमः वटवेशभृदे नमः कोष्णे नमः गभास्तये नमः चन्द्रवदनाय नमः कमलाधाराय नमः महामायने नमः मायाधाराय नमः ओम कैवल्याय नमः दात्रे नमः चोरग्नाय नमः अनन्तमूर्तये नमः लोकनाशनाय नमः आनन्दाय नमः शिखण्डीकृतकुम्भनाय नमः राम्भाय नमः राम्भाय नमः राम्भाय नमः नन्दस्याय नमः ओम श्यामकन्दराय नमः ओम सुब्रह्मण्याय नमः ओम गुहाय नमः श्री सुब्रह्मण्येश्वर स्वामिने ओम श्रीवल्ली देवसेन समेत श्री सुब्रह्मण्येश्वर स्वामिने नमो नमः नानाविध परिमल पत्रपुष्पाक्षतपूर्वक ब्रह्मणे नमः मध्ये मध्ये उदकवारीयं समर्पयामि अमृताभिधानमसे उत्तरापोषणं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि मुखे शुद्ध आचमनीयं समर्पयामि दक्षिणताम्बूलं समर्पयामि नमस्कारान् करोमि करद्वर्तनार्थे सुब्रह्मण्येश्वर स्वामिने नमः आये देवसेन समेत सुब्रह्मण्येश्वर स्वामिने नमः दिव्यनीराजनदेवं दर्शयामि नमस्कारान् करोमि वल्ली देवसेन समेत सुब्रह्मण्येश्वर स्वामिने दिव्यं पुष्पार्थे पादारविन्दयोः अक्षतां समर्पयामि नमस्कारान् करोमि छत्रमाचार्यामि आन्दोलिकनारोहयामि गजानारोहयामि अश्वानारोहयामि समस्त राज्योपचार शक्त्योपचार भक्त्योपचार देवोपचार पूजन सर्वात्मका सर्वं श्री वल्ली देवसेन समेत सुब्रह्मण्येश्वर स्वामी देवता प्रियंता आचरित सुब्रह्मण्येश्वर स्वामी अभिषेकनार्चन पूजनेन सर्वात्मका सर्वं श्री सुब्रह्मण्येश्वर स्वामी देवता दिव्य चरणारविन्दार्पणमस्तु नमः पदवे कवेनां विशर्विप्रासे नमः मानोरणेह गोचर समानाय प्रमोषे अस्मिन् कले हस्तवर्णाय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि समर्पयामि स्नानो आपो इष्टाय भव कालपूजेतदा तनः साक्षरेयो वशवदनोरथः स्नानं समर्पयामि सर्वोपचार अस्मिन् कले हस्तवर्णाय नमः स्नानं समर्पयामि गन्धमु पस्पु कुङ्कुम श्रीगन्धान्तरीश्वरीं सर्वभूतानां भगवत्प्रियेष्ण्यो समर्पयामि समग्रवीर्यं वदोरिमागं समेत पश्यता पुष्पाणि ब्रह्मर्चः आशम्य कोमला यशदान विचित्रः वासोपसाना मारुतवास्तवम् ओम तुंगरत्नमकुटं कुटीलाग्रकेशं शास्त्रानुष्ठवरदं शरदां देवं पुष्पराग्रेगानुगुणां सस्मानि मृदां मृदां विभ्राणाकरपङ्कजाकृते मदगास्कन्दादिरुणां विभुं शास्त्रारं शरणं नमामि सुतं त्रैलोक्यसम्मोहनाम् अदा श्री अष्टादशोपानाधिष्ठानदेवताभ्यो नमः सर्वावतारार्थे अक्षतानि समर्पयामि ध्यान ओम गन्धाक्षपुष्पाणि प्रभ्यर्च सुमङ्गलीयं वदोरिमागं समेत पुष्यतां कामिनाथ काम संभवा या गंगोरियास देवालय या राशमणिनासः दिवासा बलान् ज्येष्ठ लक्ष्मीर्नाशयाम्यहो
समर्पयामि साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं निवेदयामि महाशास्त्रे नमः श्रीधर्मशास्त्राय नमः पादालक्षत्रवेण्डि ध्यायामि समर्पयामि आवाहयामि समर्पयामि स्वामिं सर्वजगन्नाथाभ्यावत्पूजावसानकाद्यं समर्पयामि श्रीधर्मशास्त्राय नमः श्रीधर्मशास्त्राय नमः आचमनीयं समर्पयामि श्रीधर्मशास्त्राय नमः ओम आपोष्यामयो भवाताहुते सस्पिञ्जराय त्वहे मदे मदीनां पदये नमो नमः वरुषाय व्याधिनेनां पदये नमो नमः हरिकेशाय उपवीदने पुष्टानां पदये नमो नमः भवस्येक्षे पदये नमो नमः रुद्राय तदाविने क्षेत्राणां पदये नमो नमः सूताय हत्याय वनानां पदये नमो नमः रोहिताय स्तपदे वृक्षाणां पदये नमो नमः मन्त्रणे वाणिजाय वृक्षाणां पदये नमो नमः भवन्तगे वारिवस्कृताय औषधीनां पदये नमो नमः उच्चैर्घोषाय गन्धे देवतेनां पदये नमो नमः कृष्णवेदाय धावते सत्त्वानां पदये लालोऽभिषेकं सन्निधिलोऽभिषेकं धर्मशास्त्राभिषेकं सन्निधिलोऽभिषेकं धर्मशास्त्राभिषेकं अभिषेकमय्या अय्यप्प अभिषेकमय्या अय्यप्प स्वामी आबू पेरुगो तिच्चामయ్యా అయ్యప్ప నీకు పెరుగాభిషేకమయ్యా అయ్యప్ప ఆబూ పెరుగో తిచ్చామయ్యా అయ్యప్ప నీకు పెరుగాభిషేకమయ్యా అయ్యప్ప స్వామి ఆబూ పెరుగో తిచ్చామయ్యా అయ్యప్ప నీకు పెరుగాభిషేకమయ్యా అయ్యప్ప పెరుగాభిషేకం పెరుగాభిషేకం స్వామి వారికయ్యా పెరుగాభిషేకం శాస్త్రకయ్యా పెరుగాభిషేకం అయ్యా పెరుగాభిషేకం వారికయ్యా పెరుగాభిషేకం శాస్త్రకయ్యాభిషేకం ధర్మశాస్త్ర కోవెలలో అభిషేకం ధర్మశాస్త్ర కోవెలలో అభిషేకం तपसो सूर्यस्य रश्मिभिः अय्यप्प अय्यप्प निकुनियाभिषेकमय्या अय्यप्प निकुनियाभिषेकमय्या अय्यप्प स्वामी श्रीधर्मशास्त्राय नमः आज्याभिषेकानन्तरं दिव्यनीराजनं समर्पयामि नीराजनानन्तरं शुद्धा आचमनीयं समर्पयामि रक्षां धारयामि नमस्कारान् करोमि निज माध्वे सन्तोषते मधुरत्नपदोषमदवत्पाद्यमगुम्रजः मदज्जवरस्नपिता मधुमागमानस्पतिर्मधुमागमसूर्यः माध्वे
सभापतिभ्यश्च वो नमो नमः श्रेयभ्य अश्वपतिभ्यश्च वो नमः कुट्टतेने चच्चमय्या अय्यप्प नीकुलेनाभिषेकमय्या अय्यप्प कुट्टतेने चच्चमय्या अय्यप्प नीकुलेने चच्चमय्या अय्यप्प नीकुलेनाभिषेकमय्या अय्यप्प कुट्टतेने चच्चमय्या अय्यप्प स्वामी शास्त्रा सन्निधिलो अभिषेक धर्मशास्त्रा कुवेलो अभिषेक शास्त्रा सन्निधिलो अभिषेक धर्मशास्त्रा कुवेलो अभिषेक स्वामी शास्त्रा सन्निधिलो अभिषेक धर्मशास्त्रा कुवेलो स्वादन्द्राय सर्वेदनाम्ने स्वादनमित्राय वरणाय वायवे बृहस्पतये नमो नमो ऋतुभ्यो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रियाय नमो बृहते जपतिश्रेयसे नमो वृद्धाय संवृत्वने नमो अग्र्याय च प्रथमाय नमः आजवेजाशराय नमः शीघ्रियाय च शीघ्राय च पूर्वजाय च परजाय नमो धमाय नागल्पाय नमो जगन्याय बुद्धियाय नमः सोभ्याय च सत्याय नमो याम्याय अमृताभिषेकमय्या स्वामी पंचामृतं सत्यामय्या नीको अमृताभिषेकमय्या अभिषेकमय्या अमृतं सत्यामय्या अमृताभिषेको अमृताभिषेको स्वामी अमृताभिषेकं आस्ताकीय अमृताभिषेको शास्त्रा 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 सन्निधिलो अभिषेकं शास्त्रा कुवेलो शास्त्रा सन्निधिलो अभिषेकं शास्त्रा सन्निधिलो अभिषेकं धर्मशास्त्राय प्रभात्याय नमः हिरण्याय ब्रह्मण्याय नमः त्रिपुरुषाय क्षयराय नमः पुलस्त्रये नमः घोष्याय गौध्याय नमः सर्वे नमः किदते च प्रकिदते नमः भक्तिरेभ्यो नमः चण्डया चमरराजे समर्थ प्रणीतो महातपदमानोर भगवान औक्षन्दपदमानो क्षतो मानावरे विनरम्मतः स्तोखेन्द्रगे मानायुष्मान औकोशमान अस्मेषुरीरयः क्षाय कृत्रिम मदानाजर विनाकपि प्रदागहे यास्ते शास्त्रकं हेतयोन्यस्त्रिव बन्धुदा नमः नमसे नीलग्रीवा शतिकण्ठाः शर्वादोक्षमाचराः ये तीर्थानि विचरन्ति सुगावन्तो न शङ्गिनः योषदेशयो रुद्रो
विश्व भुवनानि मे तस्मै रुद्राय नमोऽस्तु सहस्रमे दम्बानावर्त्योर्वर्त्यायः तानिर्वर्धता या फलनेर्या फला पुष्पाय च पुष्पिनी प्रसोतास्तानो मञ्जल्लमोहदः अलम्मनारदबलपुत्र वाक्चमे पदचमे चक्षुश्रमे श्रोत्रचमे चलने पदचमे सहजमाय च मे जलाजमात्मा च मे तनु च मे शर्म च मे फलसाभिषेकन पूर्वक अभिषेकन स्नानं समर्पयामि अभिषेक प्रियने कर्धमेन प्रजा पूजा महितं भवकर्तमा श्रियं वासय मे कुले आदरं पद्ममानने आपशदन्तक्षाणि नीतव समे गृहे जदेवे मातरं आवहजातवेद लक्ष्मीमनभामिनी यस्यां हिरण्यं प्रबोधं गावो दास्योष्वान् नित्यं पुरुषानमो यच्छति प्रेतो भूत्वा जह्यादा भोगधनं दानं श्रीमादा विगोरदं दानां भवजमानायुष्मन्तं करोतमां ओम सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः वेनादेवमे भवस्ममां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय वित्तंजमे विच्चिच्चमे भूतंजमे भूतचमे वसंजमे वसंजमे कर्मजमे चमे अर्थचमे मच्चमे दिच्चमे गदिच्चमे अग्निचमेन्द्रचमे सोमचमेन्द्रचमे रविदाचन्द्रचमे सरस्वती रुद्रचमे यानो यज्ञेन कलवदां चक्षुर् यज्ञेन कलव पञ्चविगुंसतिच्चमे सप्तविगुंसतिच्चमे नवविगुंसतिच्चमे एकत्रिगुंसतिच्चमे त्रिगुंसतिच्चमे वाजश्च प्रथमश्च वेदाश्च क्रतश्च सुवश्च मूर्धात् अभिषेक प्रियने स्वामी और
శరణం శ్రీ శబరీశ